स्वस्ति न इन्द्रो वृहस्पतिः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहस्पतिर्मरुतः वृष्णिमातरः शुभङ्गवानो विदधे भुजगमयः अग्नि जिह्वा मनवः सूर्यचक्षुषो विश्वेनो देवा अवसागमान्यः भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुं स्वस्तनुर्विवसेमहि देवहितं यदायुः शतमेनो शरदो अन्ति देवाय त्राणचक्रा जलशान्तनो नाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारिकतायुर्गन्तो अदितिगौरदितिरन्तरिक्षमदितिर्मा